नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं षोडशः सर्गः। वालिसंहारः। तामेवं ब्रुवतीं तारां तारादिपनिबाननां वाली निर्भक्सयामास वचनं चेदमब्रवीन्। गर्जतोऽस्य स संरम्भं भ्रातुशत्रोर्विशेषतः मर्शयिष्याम्यहं केन कारणेन वरानने। अदर्शितानां शूराणां समरेष्वनिवर्तिनां दर्शनामर्शनं भीरु मरणादतिरिच्यते। सोढुं न च समर्थोऽहं युद्धकामस्य संयुगे सुग्रीवस्य च संरम्भं हीनग्रीवस्य गर्जतः। न च कार्यो विषादस्ते राघवं प्रतिमत्कृते धर्मज्ञश्च कृतज्ञश्च कथं पापं करिष्यति। निवर्तस्व सहस्त्रीभिः कथं भूयोऽनुगच्छसि। सौहृदं दर्शितं तारे मयि भक्तिकृता त्वया। प्रतियोत्स्याम्यहं गत्वा सुग्रीवं जहि सम्भ्रमं दर्भमस्य विनेष्यामि न च प्राणैर्वियोक्ष्यते। अहं ह्याजिस्थितस्यास्य करिष्यामि यथेप्सितं वृक्षैर्मुष्टिप्रहारैश्च पीडितप्रतियास्यति। न मे गर्वितमायस्तं सहिष्यति दुरात्मवान् कृतं तारे सहायत्वं सौहृदं दर्शितं मयि। शापितासि मम प्राणैः निवर्तस्व जनेन च अहं जित्वा निवर्तिष्ये तमहं भ्रातरं रणे। तं तु तारा परिष्वज्य वालिनं प्रियवादिनी चकार रुदती मन्दं दक्षिणा सा प्रदक्षिणं। ततः स्वस्त्ययनं कृत्वा मन्त्रविद्विजयैषिणी अन्तःपुरं सहस्त्रीभिः प्रविष्टा शोकमोहिता। प्रविष्टायां तु तारायां सहस्त्रीभिः स्वमालयं नगरान्निर्ययौ क्रुद्धः महासर्प इव श्वसन्। सनिष्पत्य महातेजाः वाली परमरोषणः सर्वतश्चारयन् दृष्टिं शत्रुदर्शनकाङ्क्षयाम्। सददर्श ततः श्रीमान् सुग्रीवं हेमपिङ्गलं सुसंविदमवष्टब्धं दीप्यमानमिवानलं। सतं दृष्ट्वा महावीर्यं सुग्रीवं पर्यवस्थितं गाढं परिददे वासः वाली परमरोषणः। स वाली गाढसंवीतः मुष्टिमुद्यम्य वीर्यवान् सुग्रीवमेवापि मुखः ययौ योद्धुं कृतक्षणः। श्लिष्टमुष्टिं समुद्यम्य संरब्धतरमागतः सुग्रीवोऽपि तमुद्दिश्य वालिनं हेममालिनं। तं वाली क्रोधतां राक्षः सुग्रीवं रणपण्डितम् आपतन्तं महावेगम् इदं वचनमब्रवीन्। एष मुष्टिर्मया बद्धः गाढसंनिहिताङ्गुलिः मया वेगविमुक्तस्ते प्राणानादाय यास्यति। एवमुक्तस्तु सुग्रीवः क्रुद्धो वालिनमब्रवीन् तव चैव हरन् प्राणान् मुष्टिपददु मूर्धनीं। ताडितस्तेन संगृद्धः तमभिक्रम्य वेगितः अभवच्चोनिदोद्गारी सोत्पीड इव पर्वतः। सुग्रीवेन तु निःशङ्कं सालमुत्पाट्य तेजसा गात्रेष्वभिगतो वाली वज्रेणेव महागिरिः। स तु वाली प्रचलितः सालताडनविह्वलः गुरुभारसमाक्रान्तः नौससार्देव सागरे। तौ भीमबलविक्रान्तौ सुपर्णसमवेगिनौ प्रवृद्धौ घोरवपुषौ चन्द्रसूर्याविवाम्बरे परस्परम् अमिद्रग्नौ
चित्रान्वेषणतत्परौ ततो वर्धत वाली तु बलवीर्यसमन्वितः सूर्यपुत्रो महावीर्यः सुग्रीवः परिहीयते वालिना भग्नदर्भस्तु सुग्रीवो मन्दविक्रमः वालिनं प्रति सामर्षः दर्शयामास राघवं वृक्षैः सशाकैः सशिखैः वज्रकोटिनिभैर्नखैः मुष्टिभिर्जानुभिः पद्भिः बाहुभिश्च पुनः पुनः तयोर्युद्धमभूद्घोरं वृत्रवासवयोरिव तौ शोणिताक्तौ युध्येतां वानरौ वनचारिणौ मेघाविव महाशब्दैः तर्जयानौ परस्परं हीयमानमता पश्यन् सुग्रीवं वानरेश्वरं प्रेक्षमाणं दिशश्चैव राघवं च मुहुर्मुहुः ततो रामो महातेजाः आर्तं दृष्ट्वा हरीश्वरं शरं च वीक्षते वीरः वालिनो वधकारणात् ततो धनुषि सन्ताय शरमाशीविशोपमं पूरयामास तच्चापं कालचक्रमिवान्तकः तस्य जाधलघोषेण त्रस्ता भद्ररथेश्वराः प्रदुद्रुवुर्मृगाच्चैव युगान्त इव मोहिताः मुक्तस्तु वज्रनिर्घोषः प्रदीप्ताशनिसन्निभः राघवेण महाबाणः वाली वक्षसि पातितः ततस्तेन महातेजाः वीर्योत्सिक्तकपीश्वरः वेगेनाभिगतो वाली निपपातमहीतले इन्द्रध्वज इवोद्धूतः पौर्णमास्यां महीतले आश्वयुक्समये मासि गदश्रीको विचेतनः नरोत्तमकालयुगान्तकोपमं शरोत्तमं काञ्चनरूप्यभूषितं ससर्जदीप्तं तममित्रमर्दनं सधूममग्निं मुखतो यताहरः अधोक्षितशोणिततोयविस्रवैः सुपुष्पिता शोक इवानिलोद्धतः विचेतनो वासवसूनुराघवे बिभ्रंशिदेन्द्रध्वजवक्षितिं गतः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे वालिसंहारो नाम षोडशः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।